సంకల్పం చెప్పబడుతుంది. అందరూ శ్రద్ధగా సంకల్పాన్ని పలకాలి. అందరూ చెప్పండి. శ్రియః కాంతాయ కళ్యాణ నిథయే నిథయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః శ్రౌత స్మార్త ఆదికం కర్మ నిఖిలం येन सूत्रितं तस्मै समस्त वेदार्थ विदे विखनसे नमः शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्व विघ्नोपशान्तये श्री गोविंद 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 अथ भगवतो महापुरुषस्य महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथम पादे जम्बूद्वीपे भारतवर्षे भरतखंडे शकाब्दे मेरोः दक्षिणे पार्श्वे आदिवराह क्षेत्रे वेंकटाचले कल्याण मंडपे भगवत भागवत आचार्याणां सन्निधौ एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीमते अखिलांडकोटि ब्रह्मांड नायकस्य श्रीभू नीला समेत श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सवम् अस्य यजमानस्य अंदरू मी गोत्राన్ని మనసులో స్మరించండి. మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనసులో స్మరించి స్వామి వారిని మనసారా ప్రార్థించండి. అందరూ చెప్పండి. మమ సహకుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే सर्व अनुकूल सिद्ध्यर्थं श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सवं श्री वैखानस
भगवच्छास्त्र मार्गेण आचार्य मुखेन अहम कारयिष्ये सर्वं श्री श्रीनिवास अर्पणमस्तु। महोत्सवाकिंजकर्मणि परिस्तरण सर्वोपकरण सुत्यर्थम सर्वत्र प्रोक्षणार्थम शुद्धि पुण्याहवाचनाख्यं कर्म करिष्यन्नादो निर्विघ्नेन प्रसमा आवाप्यर्थम विश्वक्सेन आराधनाख्यंजकर्मणि तरंगकरकाराधनं करिष्ये। ओम धाराजुरप्त सुरमानशेषु धरत्तरित्व परिपूर्णेषु अपोभिगृह्णन् प्रतिमादगिष्ये कृणोमि दत्ताकं सुदर्गं सुधर्मा इदमावश्यमा शुभतमा शान्ता शान्तरमा शुभा शुभतमा पूता पुतरमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः ये देशनं वर्णये सहस्रं यज्ञयापाशामितरा पुरुत्रा तेभ्यो न इन्द्रस्य विदोदविष्णुर्विष्णे देवा अमञ्जन्त भरतस्वस्या अस्मिन् कुम्भे ओं वर्णमावाहयामि प्रचेतसमावाहयामि तत्तां प्रधरमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः आसनं समर्पयामि वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः प्रचेतसे नमः रक्ताम्बरधराय नमः यादस्पतये नमः नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् वरुणाय नमः सर्वोपचारान् समर्पयामि आदौ निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहं सिंहचक्रसमन्वितं जिगापदं सर्गकेतं सुपुष्पसमाहनं पूर्वाषाढोत्तमं देवं दक्षिणामकमर्चयेत् आग्ने यस्मादजामहे त्वा विश्वेशदात्तं हि दौलशुम्भो वैराजन्ते दुहदनिधत्तां प्रयिष्याम देशो विबधानामनादर्यामि सस्तान्तरितां दधातु पद्माकारमण्डले मुम्बोः विश्वक्सेनमावाहयामि ओं शान्तमावाहयामि ओं हरमावाहयामि ओं अमितमावाहयामि ओं नित्यानुवाजनमावाहयामि तद्दक्षिणे सूत्रपतिमावाहयामि वामे जगामावाहयामि सूत्रपति समेत श्री विश्वक्सेनाय नमः आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाय नमः पुष्पाणि समर्पयामि विश्वक्सेनाय नमः शान्ताय नमः हराय नमः अमिताय नमः नित्यानुभाजिने नमः सूत्रवत्यै नमः जयायै नमः सूत्रवती जगा समेत श्री विश्वक्सेनाय नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्मात् नान्यमुपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानं परसमाप्यया
कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भवद्भरणज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये वात्स्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु प्रजापति प्रजां प्रजापतिः शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां शुभानि अतो देवा अवन्तरो यतो विष्णुर्विक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विक्रमे त्रेधा नदधे पदं समूढमस्य भागं स्वरे त्रीणि पदा विक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यति यतो व्रतानि पुष्पसे इन्द्रस्य गिद्यस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुरादनं तद्विप्रासोऽपि पञ्चमोजा कृपाकं सस्समिन्धरे विष्णोर्यत्परमं पदं द्रविणोदा द्रविणसस्तुरस्य द्रविणोदास्सनरस्य प्रियं सते द्रविणोदा वीरपदे मिषन्नो द्रविणोधारा सते दीर्घमायुः भद्रं कर्णे विस्तृणुयामदेवा भद्रं वस्येमाक्षभिर्यजत्राः स्तरेरङ्गैः स्तुष्टुवाकं सस्तनोभिर्विषेम देवहितं यदायुः यत्पुण्यं नक्षत्रं दत्पक्कुर्वीदोपव्यषं यदा वै सूर्यपदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् क्रमेण यत्कारी स्यात् न्याह एव कुरुते ओं भूः भूर्भुवस्वरोमस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाकोटि ब्रह्माण्डनायकस्य श्री भूनीलासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यकर्मणि सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्तो भ्रमन्त पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृत्तस्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति न बृहस्पतिर्दधातु ओं भूः भूर्भुवस्वरों श्री भगवदाग्नया भवत्किङ्कररूपं सर्वत्र प्रोक्षणार्थं पुण्याहं स्वस्तिं भवन्तो भ्रमन्तकर्मणि स्वस्ति पुण्याहं स्वस्तिं भवन्तो भ्रमन्तकर्मणि स्वस्ति पुण्याहं स्वस्तिं भवन्तो भ्रमन्तकर्मणि स्वस्ति रुद्ध्यास्म हव्यैर्नमसोपसत्या मित्रं देवं मित्रधेयन्नो अस्ति अनुराधान हविषा वर्धयन्तः शतञ्जीवेम शरदशमीराः पूर्वोक्तकर्मणि पूर्वोक्तयमानाय पुण्याहं वृद्धिं भवन्तो कर्मर्ध्यनां पुण्याहं वृद्धिं भवन्तो भ्रमन्तकर्मर्ध्यनां पुण्याहं वृद्धिं भवन्तो भ्रमन्तकर्मर्ध्यनां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयो भवस्तानपूर्जे तथातन महेरणा यचक्षसे यो पश्यपदमोरसस्तुस्य भारगतेहनः उषतीर्ममातरः तस्मा अरङ्गमामवो यस्य क्षया जजन्वधः आपो जनयथा जनः ॐ पवमानस्सुवर्जनः पवित्रेण वजर्षणिः यः पोदा सपनातमः यस्यै वक्मे स्तवो वेदपृष्ठाः तयामदन्तस्सदवार्त्येषु वयकृस्यामवतयोरयीनां वैश्वानरो रश्मिभिर्मापुनात् वादप्राणिनी शिरोमयो भूः द्यावा पृथिवीपयसापयोभिः अर्दावनी जिग्निये मापुनीतां बृहद्भिः सवितस्त्रुभिः वरिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपनता येनापो दिव्यं कृशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पापमानीरध्येति ऋषिभिः सम्भृतकं रसं सर्वकं सपूतमस्यादि सुतिडं मातरिश्वना पापमानीर्यो अध्येति ऋषिभिः सम्भृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सत्परमधोदकं पापमानी स्वस्त्यजनीः सुदुःखाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणे समृतकं हितं पापमानीर्तिशन्तनः यमल्लोकमधो अमं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पापमानी स्वस्त्यजनीः सुदुःखाहि घृतश्चितः ऋषिभिः सम्भृतो रसः ब्राह्मणे स्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शितोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सह वा पुनात् सोमस्वस्त्यावरणः समीच्या यमो राजा प्रमृणाभिः मा जातवेदामूर्तिगिन्त्यापणात् तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातभेषजं षण्णो अस्तुद्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः यान्ति देवार्त्यजो मार्जयन्तां दक्षिणायान्ति मासाः पितरो मार्जयन्तां प्रतीत्यान्ति ग्रहाः पशवो मार्जयन्तां मदीत्यान्ति स्यापा
वोषधयो वनस्पतयो मार्जयन्तामूर्ध्वाजान्ति यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्तामदोधराधरैर्नागेभ्यो मार्जयन्ताम् अनोरणीयान् महदो महीयान् आत्मा गुहायां निहितोऽस्य दिन्तोः तमकृतं पश्यति वेदशोको धातुप्रसादान् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्कजः समिधः सप्त जिह्वाः सप्त इमे लोका ये चितरन्ति प्राणा गुहाशयान् निहिताः सप्त सप्ता अतः समुद्रा यदयस्य सर्वेऽस्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः अतस्य विश्वावोषधयो रसास्य येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मादेवानां पदवीक्रमीणामृतर्विप्राणां महिषो मृगाणां श्येनो वृद्धानां अजामेकां लोहितशुक्लकृष्णां पक्वीं प्रजां जनयन्तीं स्वरूपाम् अजोक्येकोजमानो नुधे तेजः आत्येनां भक्तभोगा मजोऽन्यः अगुंसश्च दिशत्वसुरन्तरिक्षसद्धोता वेदिशदतिथिर्दुरो न सदे ऋषद्वा सद्रुत सत्यो मदब्जा गोजा अर्धजा अद्रिजा अर्धं बृहत् वरुणाय नमः विश्वक्सेनाय नमः प्रपादर्घ्याजमनीं समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च ओम यमर्पयन्ति मनयो हविर्योजो हि दानवबुधा विराजन्ने सम्मयदोषायस्याननाग्निविप्राणि पतन्तु ओम श्रीसमावाहयामि सहस्रदीर्घमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि रक्षासूत्र अधिष्ठान देवताभ्यो नमः शेषाय नमः आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुष्पाणि समर्पयामि गुडोपहारं वेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि
ఓం స్వస్తి నో మిమేదామశ్వినా భగ స్వస్తి దేవ్యదీతర నర్వణాః స్వస్తి పూషా అసూరో దధాతన స్వస్తి ద్యావా పృథివీ సుచేతనా స్వస్తయే వాయుమపప్రభామహే సోమం స్వస్తి భవానస్య యస్పతిః బృహస్పతిం సర్వాగణం స్వస్తయే స్వస్తయా ఆదిత్యాసో భవంతు నః విశ్వే దేవానో అద్య స్వస్తయే వైశ్వానరో వసూరగ్ని స్వస్తయే దేవామంత్రభవ స్వస్తయే స్వస్తి నో రుద్రః పాత్తం మహాసః స్వస్తి మిత్రావరుణ స్వస్తి బధ్యైరేవతి స్వస్తి న ఇంద్రశ్చాగ్నిశ్చ స్వస్తి నో అదితే కృధి స్వస్తి బంధామనోజరేమ సూర్యాదింద్రమథా వివ పునర్దదాగ్నదాజానదా సంగామేమహి స్వస్త్యానంతార్క్షమరిష్టనేమిం మహద్భూతం ద్వాయసం దేవతానాం అసురగ్నమింద్రాసకం సమత్సు బృహద్యశోనావామిమారోహేమ అంభోముచామాంగిరా సంగయం జ స్వస్త్యాత్రేయం మనాసా జదారక్ష్యం पर्यातवानिशरणं प्रबध्ये स्वस्तिशं बाधे स्वभायन्नो अस्तु शुभागुं शुभाम्
इंद्रशुद्धो न आगहि शुद्धः शुद्धाभिरोधिभिः शुद्धोर्यं निधार्य शुद्धो ममत्ति सौम्यः इंद्रशुद्धो हिनो अर्यं शुद्धो वृत्राणि दाशति शुद्धो वृत्राणि जग्नहि शुद्धो वाजं शिराजति मय देवात्रमणवाजमय देवहोदिः देव्या होतारावणहिन्तपूर्वेरिष्टा स्यामधनवासुवीराः मक्यं जिदन्तमयान हव्याकोति सत्यामन सौमे अस्तु ये नौमानिकाङ्कतवच्चनाहं विश्वे देवासो अधिभोजतामे देवी विश्वे देवास यहमेरयद्धं महास्महि प्रजगामातनोभिर्मानधामत्वशते सोमराजन्ने जातवेदो भुवनस्य नेदयः तपसो युत्यनिश्यते अग्निमश्वत्थादरिह व्यवाहकं शमे गर्भाञ्जनगण्योमयो भूः घृतप्रतीको कृतयो नमस्यान्नम् घृतपृशस्त्वाजरितो वहन्ति घृतं पिबन् सुखिदाजिक्षिदेवान् आयुर्ता अग्ने हविजोजुषाणो घृतप्रतीको कृतयो निरेधे घृतं पीत्वा मदजारकव्यं पिदेव पुत्रमभिरक्षदादिवम् अदितेन मन्यस्वा हनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रसुवा ब्रह्मजिज्ञानं प्रथमं पुरस्ताद्विधीमतस्सुरुचो वेनावः समुद्रया पुपवा अस्य विष्टासतश्च योनिवसतश्च विवः ॐ भूब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः गिदमासनं सोमो धेनुकं सोमो अर्वन्तमासकं सोमो वीरङ्करमन्यन्तराते साधन्यं विदत्यकं तुभेयं विदुश्रवणं योदरास तस्मै ॐ भूस्वमवाहयामि ॐ भवर्यज्ञाङ्गमवाहयामि ॐ सवृन्दमवाहयामि ॐ भूर्भवस्वश्चन्द्रमवाहयामि सोमस्य गिदमासनं ब्रह्मणे नमः सर्वोपचारान् समर्पयामि सोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयुक्तं देवतावर्धयित्वं नागस्य पृष्ठेयमानोऽस्ते सप्तर्षीणागं सुहृदां चित्रलोकस्तत्रेमं युक्तं चिदमानं च धीः ॐ प्रोक्ष्या सोम प्रोक्षिष्यामि प्रोक्षयुक्तं देवतावर्धयित्वं नागस्य पृष्ठेयमानोऽस्तु सप्तर्षीणागं सुहृदां चित्रलोकस्तत्रेमं युक्तं यजमानं च धीः ॐ प्रोक्ष्या पवित्रे स्तो वैष्णव्ये स्तो यज्ञये स्तो वाजिभूते स्तो विष्णोर्मणधा भूते स्तो यज्ञस्य पावने स्तः परशुरश पवित्रे स्तो वैष्णव्यो देवसविदप्रसवनात्तच्छित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिरापो देवीरग्रे भवो अग्रे कुमोऽग्रयमं यज्ञं लगिताग्रे यज्ञमदन्धत्त युष्मानिन्द्रो वृणीत वृत्रतूर्ये यूयमिन्द्रमवृणीर्धं वृत्रतूर्ये प्रोक्षितास्था कृष्णोऽस्याखरेष्टोऽग्नये त्वा स्वाहा वेदर्जबर्हिते त्वा स्वाहा बर्हिर्षे सृभ्यस्त्वा स्वाहा दिवे त्वा अन्तरिक्षायित्वा पृथिव्यै त्वा आपोषायत्वा विष्णुमावाहयामि महाविष्णुमावाहयामि सदाविष्णुमावाहयामि व्यापिनारायणमावाहयामि ब्रह्मण्डप्रणीष्यामि गिरमानवाजं यच्छाप्रणय यज्ञं देवतावर्धयित्वन्नागस्य पृष्ठेयमानोऽस्तु सप्तऋषीणागं सुहृदां यत्र लोकस्तुत्रेमं यज्ञं गिरमानं च धीः ॐ प्रणया सोमापप्रणीष्यामि गिरमानवाजं यच्छाप्रणय यज्ञं देवतावर्धयित्वन्नागस्य पृष्ठे यजमानोऽस्तु सप्तऋषीणागं सुहृदां यत्र लोकस्तुत्रेमं यज्ञं गिरमानं च धीः ॐ प्रणया को भोजनक् स भोजनक् पात्राणि देवयत्याये ओम प्रजापतिमावाहयामि इंद्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माण्डमावाहयामि इंद्रमावाहयामि वसुरावाहयामि मरुदावाहयामि रुद्राणावाहयामि अपावोपस्पृश्या श्रीमहाविष्णुमावाहयामि बृहत्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवता सोममावाहयामि औपासनयज्ञमावाहयामि यज्ञदेवता विश्वेभ्यो देवेभ्यो नवाहयामि सर्वान् देवानावाहयामि आज्यभागे प्रजापतये कृष्णरूपामि ब्रह्मणे कृष्णरूपामि इन्द्राय कृष्णरूपामि अग्नये कृष्णरूपामि सोमाय कृष्णरूपामि अग्नये कृष्णरूपामि सोमाय कृष्णरूपामि अग्निशोमाभ्यां कृष्णरूपामि प्रजापतये कृष्णरूपामि ब्रह्मणे कृष्णरूपामि इन्द्राय कृष्णरूपामि वसुभ्यो कृष्णरूपामि मरुद्भ्यो कृष्णरूपामि रुद्रेभ्यो कृष्णरूपामि अपावोपस्पृश्या श्री विष्णवे कृष्णं निर्वपामि बृहत्पतये कृष्णं निर्वपामि मित्राय कृष्णं निर्वपामि वरुणाय कृष्णं निर्वपामि आदित्येभ्यो कृष्णं निर्वपामि अश्विभ्यां कृष्णं निर्वपामि पूष्णे कृष्णं निर्वपामि कक्षाय कृष्णं निर्वपामि कक्षदेवता सोमाय कृष्णं निर्वपामि औपासनयज्ञाय कृष्णं निर्वपामि यज्ञदेवता विश्वेभ्यो देवेभ्यो कृष्णं निर्वपामि सर्वदेवेभ्यो जुष्टं निर्वपामि तृप्यधिस्रयामि अग्ने द्योदर्शि समिदसि स्वाहा अमृतमसि वारुणमसि अन्तरितकं रक्षो अन्तरिता अनाथयः प्रतिष्ठकं प्रतिष्ठा चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा वाक्पतिस्थापनात् चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा देवस्तापनात् चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा करसम्पूर्णावासमिधो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वाभ्यर्च्य अक्षर आज्य चरुभिः इमामे अग्निष्टकाधेन वसन्त्वेका च शतं च सहस्रं च आयुधं च निहितं च प्रगितं च अर्पदं च न्यर्पदं च समुद्रस्य मध्यं च अन्तस्य परार्तस्य इमामे अग्निष्टकाधेन वसन्तु इन्द्राय नमः अग्नये नमः यमाय नमः नृतये नमः वरुणाय नमः वाजवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सहोजसे नमः जनाप्रभवे नमः विसर्पणे नमः वैश्वानराय नमः जातवेदसे नमः अदितेन्यस्मा
हनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रसुभा षष्टिशतसहस्रान्निगितमक्षयमर्पतमानया अयन्त यद्म आत्मा जातवेदस्तेनेत्य स्ववर्तस्वजेतमर्तगिरास्मान् प्रजगा पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा नैऋत्यादीशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निसोमाभ्यागु स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपावोपस्पृश्य श्रीमहाविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्विभ्यागु स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवत सोमाय स्वाहा औपासन यज्ञाय स्वाहा यज्ञदेवत विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिकार्या ओं भू स्वाहा ओं भव स्वाहा ओं स्व स्वाहा ओं भूर्भुवः स्वः स्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविदप्राधामीः अस्य देवदेवस्य भगवतो नारायणस्य सर्गपदे प्रचोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यकर्मणि औपासनाग्नौ सर्वप्रायश्चित्तार्थं मतो देवादशत्वैष्टमहोमं होष्ये अदितेन मन्यस्वा अनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदः प्रसुमा ओम् अतो देवा अमन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभैस्वाहा इदं विष्णुर्विचक्रमे त्रिधानधरेवरं समूढमस्य भागं श्रे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यतगतो व्रतानि पुष्पशे इन्द्रस्य यज्ञस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवि विचक्षुणादरग् स्वाहा तद्विप्रासो विपञ्चमो जाग्रवागं सस्यमिन्धरे विष्णोर्यत्परमं पदग् स्वाहा ॐ भू स्वाहा ॐ भव स्वाहा ॐ स्व स्वाहा ॐ भूर्भुवः स्वः स्वाहा अदितेन्ममग्रस्ताः अनुमतेन्ममग्रस्ताः सरस्वतेन्ममग्रस्ताः देवसविदप्रासावीः దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులియరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులియరే కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు కన్నుల నిద్దురదీరా గగ్గన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు పన్నీరందియరే పావడలు నందియరే పన్నీరందియరే పావడలు నందియరే గన్నర కాళాంజి దగ్గర బట్టరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులియరే నగవులు నగుకొంటా నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు నగవులు నగు
ఎవరితో బాగాలీయరే మొగరుదేర కస్తూరి ఉండనీయరే దేవుడు దేవియునదే తెరదీయరే పూల దండలు తీసి పువ్వులియరే तस्मै समस्तवेदार्थविदे विघ्नसे नमः। अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिमितशक्त्या भ्रजमानस्य महाजलोकस्य मध्ये परिभ्रममानानामनेककोटिब्रह्माण्डानां ये पृथिवीव्यक्तेजो वायुव्याकाश अहङ्कार महदव्यक्ताख्यदत्तावरणैरावृते अस्मिन् महदि ब्रह्माण्डे आधारशक्ति श्रीवराह कूर्मानन्ताष्टदिक्कजो परिप्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानां ऊर्ध्वभागे भूलोके भवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अथो भागे महानालायमानस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावतमण्डलीकवामनकुमुदाञ्जनपुष्पदन्त सार्वभौम सुप्रदीकाख्य अष्टदिग्दण्डि चुण्डादण्डोत्तम्भिते अमरापदे तेजोपदे संयमने रक्षोपदे सिन्धुपदे गन्धवत्यनकापदे यशोपदे इत्यष्टदेवपुरी विराजिते इन्द्राग्नियमान्निर्ऋतिवर्णवायुकुबेर ईशानाख्य अष्टलोकपालकपरिपालिते लोकालोकाचलवलयिते लवणेक्षुसुरा सर्पितदिक्षेद सुप्तोदकाख्य सप्तार्णवपरिवृते जम्भूप्लक्ष कुशक्रौञ्च शाकशाल्मलि पुष्पराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलयसख्य अदृक्षद्विन्ध्यवारयात्राख्य सप्तकुलपर्वत विराजिते भारतिकम्बुरुषहारीनामृतपत्राश्वकेतुकमालक हिरण्यकरमणकौरवरशाख्य नववर्षाणां मध्ये भरतवर्षे इन्द्रकशेरुदाम्रकभस्ति पुन्नाकगन्धर्व सौम्यवर्णभरताख्य नवखण्डानां मध्ये भरतखण्डे मम अनेकजन्मसु यः जन्म निचायेत दक्षिणपर्यन्तं बाल्ययौवनकौमारवार्धकेश्वरहसि प्रकाशे च आवृत्त अनावृत्त महापादकादि समस्त दुरितक्षयार्थं दशपूर्वेषां दशापरेषां मत्तं स्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहित धामातपसङ्घातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तले सूर्यमण्डलपर्यन्तं कृतरासेन वर्षसहस्रावधाने एकैकापकर्षणक्रमेण शिवकर्षण संहितकाले श्रीहरिलोके निवासदित्यर्थं त्रिगणीकृत अग्निष्टोम अतिरात्राप्तोर्यामधान्तमनवाजपेय पौण्डरीकाश्वमेधाधि शतकृतपुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्य पदमिति चतुर्विध मोक्षफलसित्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य परव्योह विभव अन्तर्यामि अर्चावतारस्वरूपस्य श्रीभूनीलासमेत श्री श्रीनिवासस्वामिनः श्री विखनो मुनीन्द्रमदानुसारभिर्भृक्पादिभिर्मन्वादिभिर्वशिष्टादिभिः दिव्यमहर्षिभिः रिक्तगुह्य धर्मपुराण इतिहासकल्पोक्त सकलफलावाप्यर्थं कन्यादानं करिष्ये। ओम श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य सिंहचक्रशार्ङ्गकौमोदकी नन्दकस्य श्रीमतो वैकुण्ठनायकस्य श्री वैखानस भगवत शास्त्रोक्तमार्गेण आंगीरसभारहस्पत्य भारद्वाजत्रकारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह विभव अंतर्यामि अर्चावतार रूपस्य श्री महाविष्णोः परब्रह्मणो नप्त्रे आंगीरसभारहस्पत्य भारद्वाजत्रकारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूषस्य मूलप्रकृते स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्ति स्थितिलयकारण भूषस्य श्री महाविष्णोः परवासुदेव शर्मणः पौत्राय आंगीरसभारहस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुटमकुटमणिगण विसृंभित पादारविन्दस्य श्री महाविष्णोः आदिनारायण शर्मणः पुत्राय आंगीरसभारहस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहारकेयूर दिव्याभरण भूषिताय दिव्यपीताम्बरधराय दिव्यबाल्योभे शोभिताय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्य दिव्याद्भुत नित्य यौवन स्वाभाव लावण्य तेजोरुद्राकराय अखिल शाखाध्यायिनौ श्रवण नक्षत्रे मकर रासौ जाताय श्री श्रीनिवास परब्रह्मणे वराय
ऋग्यजुस्सामाथर्वण सकल वेदाध्यायिनी भार्गवत्स्यमन आप्नवान और्ववेदल पंजारुषेय प्रभरान्विता भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना सम्मोहन संसेवित पादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं अयोनिजां भृगो संकल्पदनयाम् उत्तर भर्गोणी नक्षत्रे कन्या रासो जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां दास्यामि ऋग्यजुस्सामाथर्वण सकल वेदाध्यायिनीं काश्यप आवत्सारणी ध्रुवत्रकारुषेय प्रवरान्विता काश्यपसगोत्रोद्भवीं सर्वालङ्कारपदीं सर्वाङ्गना सम्मोहन संसेवित पादारविन्दां श्री महाविष्णोः अत्यन्त मनोहरीं अत्यन्त सौन्दर्यवतीं बहु श्यामलाङ्गीं कश्यप प्रजापतेः संकल्पदनयां रेवती नक्षत्रे मीनरासो जातायां श्री भूदेवी नाम्नीं इमां कन्यां दास्यामि कन्यां कनक संवर्णां कनकाभरणैर्युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकजगीर्षया कन्यां सालङ्कृतां साध्वीं सुशीलाय समेतचेत् प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये विश्वम्भरा सर्वभूता साक्षिण्य सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्तो अस्तु।
हस्ते कुरुता अथः सीता सावित्री मांगल्यं तन्तुनानेना लोकरक्षकहेतवे कंठे बध्नामि सुभगे रक्षध्वं भुवनत्रयम् भूदेव्यै नमः मांगल्यधारण मुहूर्त सुमुहूर्त अस्तु सुप्रतिष्ठितमस्तु। तदजकुम्राजावरणो नमजिदां गिधे युक्तस्त्रीपौत्रमकन्नरोधात् स्वाहा इमं मे वरुणस्तुति हवमद्याच मृडया त्वामवश्य राजके स्वाहा तत्त्वायामि ब्रह्मणा वन्दमान सदाजा आस्ते इदमानो हविर्पिः अहेडमानो वरुणे हवोद्रिशकं समान आयुप्रमोषे स्वाहा तन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वजासुतिष्ठाः यजिष्ठो वह्निरमस्सोषडानो विश्वान्द्रेशाकं सिप्रमध्यस्मत् स्वाहा सत्वन्नो अग्ने मम भवति नेतिष्ठो अस्यापशतो व्यष्टौ अवयक्ष्मणो वरुणकं नरानो वेहमृडेकं दहमो नयेति स्वाहा त्वमग्ने अयास्यासन मनसाहितः अयासन हव्यमोहितेजानो देहिभेषटक स्वाहा ओम भू स्वाहा ओम भव स्वाहा ओम सुभ स्वाहा ओम भूर्भुवस्सुभ स्वाहा अदितेन्वमग्स्ताः अन्मदेन्वमग्स्ताः सरस्वतेन्वमग्स्ताः देवसविदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्यास्त्रपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिनाथमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाख्यकर्मणे औपासनाग्नौ लाजहोमं होष्ये अदितेन मन्यस्वा अन्मतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रुसवा इमान् लाजानामित्यभिघार्या ओम इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवरणां तदग्निरनुमन्यताम् यन्नार्युबभ्रूतेऽग्नौ लाजाना भवन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषास्त्वायुषो दोषधीनाकुम्रसेनोत्पज्जन्यस्य शुष्मेनोधस्ताममृताकुम् अणु विश्वामुतत्वया वयन्धारा बुदन्या इवा
अतिगाहे महित्विषः इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् ययन्नार्युपभ्रूते लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् ययन्नार्युपभ्रूते लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा ओम भूस्वाहा ओम भवस्वाहा ओम स्वस्वाहा ओम भूर्भुवस्वाहा अदितेन्वमग्रस्ताः नमदेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमिदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिनाथसमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाख्यकर्मणि औपासनाग्नु सर्वप्रायश्चित्तार्थमतो देवादिषट्मैष्टमहोमं होष्ये अदितेन मन्यस्वा नमदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसमिदप्रसवा ओम अतो देवा अवन्तनो यतो विघ्नविक्रमे पृथिव्या सप्तधाम स्वाहा इदं विघ्नविक्रमे त्रिधानदधेवनं समूढमस्यागं श्री स्वाहा त्रीनिपदा विक्रमे विष्णुगोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यतगतो व्रतानि पश्पशि इन्द्रस्य गित्यसखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवे वचक्षुरातर्ग स्वाहा तद्विप्रासोऽपि पञ्चमूजाग्रवागं सस्यमिन्धरे विष्णोर्यत्रमं पदक स्वाहा ओं भूस्वाहा ओं भवस्वाहा ओं स्वस्वाहा ओं भूर्भुवस्वाहा अदितेन्ममग्रस्ताः नमदेन्ममग्रस्ताः सरस्वतेन्ममग्रस्ताः देवसमिदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाख्यकर्मणि औपासनाग्नौ कर्मधात्पुण्यार्थम् उपरिष्टादन्तहोमं होष्ये अदितेन मन्यस्वा नमदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितः प्रसुभा यदस्य कर्मणोत्तरेतजं यत्पान्योनविहाकरम् अग्निष्टस्विष्टकृद्विद्वान् सर्वज्ञस्विष्टकं धोतं करोतु स्वाहा अग्नये स्विष्टकृते जोहदहुताहुतीनां कामानागं समर्थयित्रे स्वाहा अग्नये स्वाहा अग्नये नाराय स्वाहा अग्नये नपदये स्वाहा प्रजापतये स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वाभ्यो देवताभ्य स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं देवतमवश्मै स्वाहा अग्नये स्विष्टकृते स्वाहा वास्तुपदे नमो वास्तुपदये स्वाहा यन्म आत्मनो मिन्दाभूतग्निस्तत्पुनरः जातवेद विजर्षणि स्वाहा पुनरग्निश्चक्षुर्दात्मनिन्द्रो बृहस्पतिः पुनर्मे अस्मिनायमुञ्चक्षुरादत्तमक्षो स्वाहा इष्टेभ्य स्वाहा वषडनिष्टेभ्य स्वाहा भेषन्द्रच्यै स्वाहा स्कृत्यै स्वाहा दौराध्यै स्वाहा दैवेभ्य स्वाहा तनूभ्य स्वाहा ऋद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा येधोऽस्येधिषेमहि स्वाहा समितिशतेजो मयिधेहि स्वाहा यमस्य धीमहि मृत्योर्मे बाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे बाहि स्वाहा सोमस्य धीमहि चित्तं मे बाहि स्वाहा वायोर्धीमहि प्राणान्मे बाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे बाहि स्वाहा सप्तदे अग्ने सवितः सप्तदिक्मा सप्तर्षिः सप्तधाम प्रयाणि सप्तहोत्रा सप्तधात्मा यदन्ति सप्तयो निरापरस्त्वा कृतेन स्वाहा प्रतधान विद्वान् नष्टभृतेन पूर्णमाहुतिं जुहोमि मनसा प्रजापतये स्वाहा अग्निर्भुक्तं वेदर्भुक्तं ज्योर्भुक्तं पृथ्वीभुक्तं वोषाधिवनस्पतिकं धर्माप्सरसश्चैव भुक्तं अग्निर्जीर्णं वेदर्जीर्णं ज्योर्जीर्णं पृथ्वीजीर्णं वोषाधिवनस्पतिकं धर्माप्सरसश्चैव जीर्णं समन्दाम्बरहरहविजाकृतेन समादित्येदपुषभिः समृद्धिः समिन्द्रेण विश्वेभिर्देवीभिरङ्कां दिव्यं नभो गच्छति स्वाहा आद्यशेषम् इन्द्राय जुहोमि स्वाहा अग्निस्तृप् आद्यशेषम् इन्द्राय जुहोमि स्वाहा अग्निस्तृप्यदो वेदस्तृप्यदो द्योस्तृप्यदो पृथ्वीस्तृप्यदो ब्रह्माद्यास्तृप्यन्तां वोषादिवनस्पतिकन्तर्वाप्सरश्चैव तृप्यन्तां मे दक्षिणदपितरपितामहा प्रपितामहाश्चाक्षय्यमस्तृप्यन्ताम् अदितेन्ममग्रस्ताः अनुमदेन्ममग्रस्ताः सरस्वतेन्ममग्रस्ताः देवसमिदप्रासामीः आवाहनदेवताभ्यो नमः यदासं यदास्थानं प्रवेशयामि पवित्रमसि पवित्रं मे भूयात् स्वाहा पूर्णमसि पूर्णं मे भूयात् स्वाहा सदसि सन्मे भूयात् स्वाहा सर्वमसि सर्वं मे भूयात् स्वाहा अक्षतमक्षत्यै जुहोमि अक्षेतामसि मामे क्षेष्ठाः वरिष्ठाकक्मरेष्ठो क्रमवचो अपावधीं त्वेषं वचो अपावधीक स्वाहा ऊर्ध्वं यज्ञं नयितं माजीक्वर्तमत्रमेधामष्टन् पृथिव्या दिवो वा विष्णुमतमा पृथिव्या स्वाहा पश्चिमतः परिधिमपणया दक्षिणतः परिधिमपणया उत्तरतः परिधिमपणया पश्चिमतो विष्णोः सुदनमसि दक्षिणतो विष्णोः सुदनमसि उत्तरतो विष्णोः सुदनमसि
प्राच्यां विष्णोत्सुतनमसि सर्वानन्यान् परसमुख्या ग्रन्थीन् विसृज्य अर्भिः प्रोक्ष्य आप्यायन्तामिति जुहोति आप्यायन्तामापमोषधयो मरुतां पृषतयस्थतिमं गच्छ ततो नो वृष्टिमेधयस्माः शुद्ध्यन्तान् देवसदनं भूतिस्मादेर्लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमार्तयो भूतिः आदित्यः सोमो नमः भूतिस्मादेर्लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमार्तयो भूतिः आदित्यः सोमो नमः त्रयायुषं जमदग्ने कस्यमस्य त्रयायुषं तन्मे अस्तु त्रयायुषाम् दीर्घायुत्वाय बलाय शताय शतञ्च वर्चसे त्रयायुषम् आपोहिष्ठामयो भवस्तानमूर्जे दधातनामहेरणाय चक्षसे यो पश्चिमतमोरसस्तस्य भारगतनः मादरः तस्मारङ्गमामो यस्य क्षया जगन्वधः आपो जनयथाचनः आपो जनयथाचनः यत्ते अग्ने तेजस्तेनाहं तेजस्वी भूजा संयुक्ते अग्ने वर्चस्तेनाहं वर्चस्वी भूजा संयुक्ते अग्ने हरस्तेनाहं हरस्वी भूजा संमय मेधां मय प्रजामय यज्ञस्तेजो दधात मय मेधां मय प्रजामय इन्द्रियं दधात मय मेधां मय प्रजामय सूर्यो भ्राजो दधातु मन्त्रहीनं क्रियाहीनं भक्तिहीनं मुदासनाय कृतमया देव परिपूर्णं ततस्ते प्रायश्चित्तानि शेषानि होमकर्मात्मकानि वै तानि शेषावशेषानां कृष्णान् स्मरणं ब्रह्मकायेन वाचा मनसेन्द्रियेण वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि इत्यत्सकलं परस्मै नारायणायेति समर्पयामि ब्रह्मणे नमः सोमाय नमः प्रणपाजर्घ्याजमणीं समर्पयामि ब्रह्मणे नमः सोमाय नमः यदा सुखं यदा स्थानं प्रवेशयामि अग्निपुरुषाय नमः प्रणपाजर्घ्याजमणीं समर्पयामि अग्निपुरुषाय नमः गुडोपहारं निवेदयामि अग्निपुरुषाय नमः आज्योपहारं निवेदयामि अग्निपुरुषाय नमः सर्वोपचारान् समर्पयामि भगवत्समारोपणं सर्वं श्री श्रीनिवासार्पणमस्तु यज्ञेश्वराय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च
తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వి